नमो नमः श्रोतृजनाः। संस्कृतजगतः प्रसिद्धे एतस्मिन् साप्ताहिकी कार्यक्रमे अहं कार्यक्रमस्य उद्घोषिका ऋचा झा भवतां समेषां सादनं सश्रद्धं च स्वागतं करोमि। प्रियाः श्रोतारः, जानन्ति एव भवन्तः यत् साप्ताहिकी कार्यक्रमस्य प्रत्येकस्मिन् अङ्के ज्ञानवर्धनाय प्रस्तूयते सुभाषितमेकम्। तर्हि आगच्छन्तु, शृण्मः अस्य कार्यक्रमस्य प्राणभूतम् अद्यतनं सुभाषितम्, यच्च प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। आरोप्यते शिलाशैले यथा यत्नेन भूयसा निपात्यते सुखेनाधस्तथात्मा गुणदोषयोः। जैसे पत्थर को पहाड़ पर चढ़ाने में बहुत परिश्रम लगता है, लेकिन नीचे गिराना आसान होता है, वैसे ही मनुष्य का सद्गुणों से ऊपर उठना कठिन है, पर एक दोष से उसका पतन शीघ्र हो जाता है। अहो सम्यक् यथा गीतायामपि वर्णितम्, अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते, अतः प्रयासः तु करणीयः एव। श्रोतारः, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति, यत्र अद्य भगवतः श्रीगणेशस्य भावपूर्णं स्तवनं विदधाति अस्माकं सहयोगिनी रिङ्कू जोशी। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। सुन्दरम्। सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकवृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी मोदिता वेतालः। लोकसभायाः शीतकालिकं सत्रं शुक्रवासरे दिसम्बर् मासस्य 19 दिने पूर्णतां गतम्। अस्मिन् सत्रे विकसित भारत जी रामजी समानि विधेयकानि पारितङ्गतानि। प्रधानमन्त्री नरेन्द्र मोदी दिसम्बर् 15 दिनात् 19 दिनं यावत् जॉर्डन, इथोपिया, ओमान राष्ट्राणां यात्रां कृतवान्। यात्रावधौ प्रधानमन्त्री इथोपिया ओमान देशयोः सर्वोच्च सम्मानेन सभाजितः। उपराष्ट्रपतिः सीपी राधाकृष्णनः गुरुवासरे नवदिल्ल्यां कैथोलिक बिशप्स कॉन्फ्रेंस ऑफ इंडिया इत्यनेन आयोजिते वार्षिक क्रिसमस समारोहे उपस्थितः अभवत्। अत्रावसरे उपराष्ट्रपतिना उक्तं यत् क्रिसमस पर्व सर्वेभ्यः शान्ति, करुणा, विनम्रता, मानवता, सेवा सदृशानि जीवनमूल्यानि स्मारयति। दुबय्याम् आयोजिते रोल बॉल विश्वकप इति स्पर्धामालिकायां भारतेन पुरुषवर्गे महिलावर्गे च विजयश्री अवाप्ता। भारतेन पुरुषवर्गे पञ्चमवारं महिलावर्गे च तृतीयवारम् इयं स्पर्धा विजिता। धन्यवादः। अस्तु श्रोतृवृन्दाः,
पुनः उपस्थिताहं ज्ञानविज्ञानप्रभागान्तर्गतम् एकं साक्षात्कारमादाय। अस्माभिः साकं संवादाय उपस्थितो अस्ति अस्माकं सहयोगिना सुरेशचन्द्रशर्मणा सह नवदिल्लीस्थे राष्ट्रीय शैक्षणिकानुसन्धान प्रशिक्षण परिषदः भाषा शिक्षा विभागे सहायक प्राध्यापकः डॉक्टर मनीष शर्मा। कराहारविन्देः न पदाहारविन्दं मुखाहारविन्देः विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसाः स्मरामि। प्रियाः सुरभारती समुपासकाः श्रोतृवर्याः मित्राणि, अतीव हर्षस्य विषयः यत् आकाशवाण्यां संवादाय अस्माभिः सह अद्य विराजन्ते देहलीस्थे राष्ट्रीय शैक्षणिकानुसन्धान प्रशिक्षण परिषदि NCERT इत्यत्र भाषा विभागे सहायकाचार्याः डॉक्टर मनीष शर्म महोदयाः अत्र हार्दिकम् अभिनन्दनं स्वागतम्। अहमस्मि अत्र आकाशवाणी पक्षतः सुरेश चन्द्र शर्मा। नमस्काराः। आकाशवाण्याः समेषां सदस्यानाम् आयोजकानां विशेषतः डॉक्टर सुरेश शर्म महोदयानां विशेषप्रयासेन सहयोगेन च एतादृशः कार्यक्रमः सफलीभूताः भवन्ति प्रचलन्ति च। मान्याः संवाद प्रभागस्य एतस्य प्रारम्भिके अंशे प्रश्नः यत् संस्कृतं नाम किम्, अर्थात् संस्कृत भाषा विषये भवतां विचाराः के श्रोतारः ज्ञातुमिच्छन्ति। संस्कृतं नाम दैवी वाक्। संस्कृतं न केवला भाषा अपितु अस्मदीया वैदिक ज्ञान विज्ञानस्य भारतीय संस्कृतिः वर्तते। संस्कृतेन भारतीय संस्कृतिम् अधिगन्तुं वयं शक्नुमः। संस्कृत भाषा अमृता भाषा मधुरा भाषा इति सर्वत्र जनाः व्यवह्रियन्ते। अनेन संस्कृतेन संस्कारस्य उद्भावः संस्कारस्य प्रवृत्तिः जागर्ति। अतएव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इत्यपि उक्तिः सर्वत्र श्रूयते संगच्छते च। तस्मात् सर्वैः भारतीयैः संस्कृतं तु अवश्यमेव पठनीयं बोधनीयं च। सम्यक् महोदयाः, सम्प्रति प्रश्नः यत् वर्तमाने अर्थप्रधानयुगे संस्कृतम् अधीत्य युवभ्यः वृत्त्यवसराणाम् अर्थात् रोजगार इत्येतत् कृते कीदृश्याः सम्भावनाः सन्ति, कृपया ज्ञापयन्तु। अयि भो संस्कृतानुरागिणः, रोजगार विषये संस्कृतस्य द्विधा परंपरा दृश्यते। एका प्राचीन परंपरा, अपरा आधुनिक परंपरा। प्राचीन परंपरायां शास्त्राणि अधीत्य विविध विषयेषु व्याकरण साहित्य ज्योतिष वेदान्तादि विषयेषु शिक्षकाः धर्मशास्त्रिणः भवन्ति। तथा च आधुनिक परंपरायां कश्चन अनुवादकः, आयुर्वेद चिकित्सकः, इतोपि न्यायवेत्तारः तथा च वास्तुविशेषज्ञः, अभियन्ता, परामर्शकश्च इत्यादयः अवसराः रोजगारस्य संस्कृतक्षेत्रेषु बहुधा दरीदृश्यन्ते। अतः संस्कृतं पठित्वा कुत्रापि कश्चन पुरुषः महिला वा वृत्तिर्विहीनः नैव भवितुमर्हति। नाना अवसराः काले काले उत्पद्यन्ते वर्धन्ते च। तस्मादेव संस्कृतभाषां पठनाय अभिभावकाः स्वबालकान् प्रेरयन्तु इति। सम्यक् महोदयाः, यथा वयं जानीमः यत् संस्कृतभाषा आध्यात्मिकी भाषा, परम् एतस्याः भाषायाः वैज्ञानिकत्वम् अपि न न्यूनम्। एतद्विषये भवतां के विचाराः? भवन्तः जानन्ति आधुनिक समाजे समेपि जनाः विज्ञानम् आधारीकृत्य एव तत्परिचयम् अङ्गीकुर्वन्ति। किन्तु यतः विज्ञानमेव अजायत तत्कृते किं कथनीयम्? संस्कृतं भाषादृष्ट्या
ज्ञानदृष्ट्या च उभयोः पक्षयोः समृद्धं वैज्ञानिकत्वं च वर्तते। भाषाकाले वर्णानाम् उच्चारणे सति वर्णानां स्थानानि स्पष्टीभवन्ति। तालवादीस्थानं प्रायोगिकपक्षं विचार्य पाणिनिशिक्षायां कथितम् आत्मबुद्ध्या समेत्यर्थान् मनोयुङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम्। अनेन श्लोकेन वर्णानाम् उच्चारणेन च वैज्ञानिकत्वं च कथं वर्तते एतत् सर्वं सम्यक्तया स्पष्टीभवति। अतएव संस्कृत भाषा ज्ञानदृष्ट्या भाषादृष्ट्या च उभयोः पक्षयोः अत्र वैज्ञानिकत्वं प्रतिभाति। मान्य महोदयाः, संस्कृत भाषा शिक्षणाय भारतवर्षे कानि कानि प्रमुखानि संस्थानानि सम्प्रति प्रचाल्यमानानि सन्ति, अथ संस्कृत भाषायाः शैक्षणिक दृष्टिः कथं, कृपया ज्ञापयन्तु। संस्कृत विषये भारत सर्वकारस्य प्रयासः श्लाघनीयः। यतोहि केन्द्रीय संस्कृत विश्वविद्यालयत्वेन त्रिविध विश्वविद्यालयानाम् उपस्थितिः वर्तते। यथा केन्द्रीय संस्कृत विश्वविद्यालयः, लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयः, राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतौ एवं सम्मिल्य त्रिविध विश्वविद्यालयानां केन्द्रीयत्वेन केन्द्रीय संस्कृत विश्वविद्यालयत्वेन समुपस्थिताः। अत्र शास्त्री, आचार्य, शिक्षाशास्त्री, शोध कार्याणि च भवन्ति। समेषां विषयाणां सम्यक्तया अध्ययनम् अध्यापनं च भवति। इतोपि संस्कृत विश्वविद्यालयेषु महाविद्यालयेषु च संस्कृत विषयमाधारीकृत्य संस्कृत ओलम्पियाड् इति प्रतियोगिताः भवन्ति। तत्र विविध छात्राणाम् उपस्थितिः सानन्देन क्रीडामाध्यमेन तेषां संस्कृत प्रतियोगिता सम्पद्यन्ते। अतएव संस्कृतस्य अधुना स्थितिः संगणकम् आधारीकृत्य च उत्तमः वर्तते इति वक्तुं शक्यते। तथैव नवीन शिक्षानीतौ भारतीय ज्ञान परंपरायाः समावेशः जातः। भारतीय ज्ञान परंपराम् आधारीकृत्य तत्तद् विषयेषु छात्रान् तद्गतं भारतीय संस्कृतिं प्रबोध्य पाठनीयम् इत्यपि संकेतः प्राप्तः। अतएव सर्वत्र दृष्ट्वा वयं सानन्देन वक्तुं शक्नुमः, संस्कृतम् अधुना अग्रे अग्रे सरति, छात्रान् अध्यापकान् च प्रबोधयति। अस्माकम् इतोपि दायित्वं वर्तते, वयम् अन्येपि अभिभावकान् छात्रान् च संस्कृतम् अध्ययन अध्यापनाय तत्र प्रवृत्तिः कथं स्यात् इत्यपि वक्तव्यम्। आचार्य महोदये, संवाद प्रभागस्य एतस्य अन्तिमे अंशे प्रश्नः यत् संस्कृत भाषा शिक्षणाय युवभ्यः, शोधार्थिभ्यः, छात्रेभ्यश्च वा भवतां कः प्रमुखः सन्देशः? यूनां कृते विशेषः यदस्माकं गौरवशाली भारतीय संस्कृतिः, तां संस्कृतिं जानीयुः, पठेयुश्च। यदा कदा अवसरः मिलति, यदा ध्यानं तत्र प्रवर्तते, तदा अवश्यमेव संस्कृत साहित्यस्य इतिहासमपि पठन्तु। अनेन भारतस्य संस्कृतिम् अधिगन्तुं सरलतां प्राप्स्यन्ति, संस्कृतस्य मूलाधारम् अधिगमिष्यन्ति इति। मान्य महोदये, भवद्भिः ख्यापितैः वचनैः वयं धन्याः अनुगृहीताः। भवद्भ्यः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। आकाशवाण्याः समेषां सदस्यानां, विशेषतः डॉक्टर सुरेश शर्मा महोदयानां
पौनः पौन्येन धन्यवादं वितनोमि। अहो ज्ञानवर्धकः संवादः एषः। अयि संस्कृतसमुपासकाः आगच्छन्तु संस्कृतदिग्दर्शनप्रभागे, यत्र विश्वे संस्कृतसंवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी गणेश हेगडे। तृतीय ऑनलाइन संस्कृत ओलम्पियाड 2025 इति अन्तर्जालीय संस्कृत रसप्रश्न प्रतियोगितायाः अन्तर्जालीय परीक्षा जनवरी मासस्य 15-16 दिनाङ्कयोः भविष्यति। अवधेयं यदियम् अधिसूचना नवदेहलीस्थ केन्द्रीय संस्कृत विश्वविद्यालयस्य छात्रकल्याण विभागेन प्रकाशिता वर्तते। केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य राष्ट्रिय सेवायोजनायाः स्वयंसेविका छात्रा कशिश कम्बोजः जनवरी 26 आयोज्यमाने गणतन्त्रदिवस पथसञ्चालने भागं गृहीष्यति। वेरावलस्थे श्री सोमनाथ संस्कृत विश्वविद्यालये डिसेम्बर मासस्य 15 दिनाङ्के आरब्धा ऐषमः शोधकार्यशाला 24 दिनाङ्कपर्यन्तं प्रचलिष्यति। तत्रैव हि डिसेम्बर मासस्य 18 दिनाङ्के कुलपतेः प्रोफेसर सुकान्तकुमार सेनापतिवर्यस्य आध्यक्षे वैदिकगणितकार्यशालायाः उद्घाटनम् अभवत्। दिल्ली विश्वविद्यालयस्य संस्कृत विभागेन भारतीय दार्शनिक अनुसन्धान परिषदः सहयोगेन भारतीय ज्ञानपरम्परा एवं महाकवि कालिदासः इत्येतस्मिन् विषये गत 17-18 दिनाङ्कयोः द्विदिवसीया अन्ताराष्ट्रिय शोधसङ्गोष्ठी सफलतया आयोजिता। अस्तु, अधुना बालवल्लरी प्रभागे सुषमा शर्मणा प्रस्तूयते शरीरस्य अङ्गानां नामानि। बालाः, अद्य वयं शरीरस्य अङ्गानां विषये जानीमः। अत्र एकः बालकः अस्ति, तस्य नाम अस्ति माधवः। माधवनामकः एकः बालकः आसीत्। सः स्वप्ने स्वशरीरस्य अङ्गानि दृष्टवान्। तानि परस्परं चर्चां कुर्वन्ति स्म। पादः वदति, अहं श्रेष्ठः, मम कारणेन माधवः चलति। हस्तः अनुक्षणं वदति, अरे अरे, मम कारणेन माधवः लिखति, गृहकार्यं करोति, वस्तूनि आनयति च, अतः अहम् एव श्रेष्ठः। मां विना माधवः किमपि द्रष्टुं शक्नोति किम् इति नयनं वदति। कर्णः स्मितं कृत्वा कथयति, माधवः यदा मार्गे गच्छति तदा पृष्ठतः यानानां ध्वनिं यदि न शृणोति, सावधानः च न भवति, तर्हि दुर्घटना भवेत्। माधवः मम कारणेन एव शिक्षकस्य उपदेशं श्रुत्वा ज्ञानं वर्धयति, सङ्गीतं श्रुत्वा आनन्दं च अनुभवति, झटिति मुखं सूचयति, भोः सर्वे शृण्वन्तु। माधवः मम कारणेन भोजनं करोति, भाषणं करोति, शिक्षकस्य प्रश्नस्य उत्तरं वदति, मम साहाय्येन उदरमपि भोजनं प्राप्नोति। भवन्तः सर्वे सबलाः भवन्ति, अतः अहम् एव श्रेष्ठः। उदरं सूचयति, भवतु भवतु, कोलाहलं न कुर्वन्तु, वयं सर्वे माधवम् एव पृच्छामः, कः श्रेष्ठः। माधवः विचारयति, बोधयति च, मम शरीरस्य सर्वाणि अङ्गानि मम कृते उपकारकाणि सन्ति। अहं नयनाभ्यां पश्यामि, कर्णाभ्यां शृणोमि, मुखेन भाषणं करोमि, भोजनं करोमि च, उदरेण पाचनात् शक्तिं प्राप्नोमि, पादाभ्यां च चलामि, अतः भवन्तः सर्वेऽपि श्रेष्ठाः, भवन्तः सर्वेऽपि मम प्रियाः। प्रियाः सहृदयाः श्रोतारः, बालवल्लरी प्रभागानन्तरम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र अस्माकं सहयोगी कृष्णप्रसाद उपाध्यायः श्रावयति संस्कृत हिन्दी नेपाली भाषासु कानिचन वाक्यानि। अस्तु प्रियाः श्रोतारः, अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकमङ्कमादाय पुनः उपस्थास्यामहे। तावत्पर्यन्तं भवन्तः कार्यक्रममालक्ष्य स्वकीयान् विचारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् अन्तर्जालीय सम्पर्कसूत्रमस्ति nsdsanskrit@gmail.com इति। भवेत् तावत् मङ्गलम्।